पटले आभासीय गोष्ठ्यां समुपस्थितानां समेषां हार्दिकम् अभिनन्दनम्। जानन्ति भवन्तः यत् संस्कृत सप्ताहस्य कार्यक्रमः प्रचलति, तत्र अद्य तृतीयोऽयं दिवसः। इदानीं वयं विशिष्टवक्तॄणां मुखात् संस्कृतस्य वैशिष्ट्यं, समाजे संस्कृतस्य आवश्यकता, संस्कृतस्य प्रौढित्वं, संस्कृतेन संस्कारवृद्धिः इत्यादि विषयमधिकृत्य विविध प्रकारेण संस्कृतस्य गौरवविषये चर्चां कुर्मः। तत्र अस्माकं ये श्रेष्ठाः वरिष्ठाः विद्वांसाः सन्ति, तेषाम् अभिनवाः विचाराः अस्माकं पुरतः समायान्ति, येन नूनमेव अस्माकं जीवने किमपि विशिष्टं भवति सिद्धम्। विशेषरूपेण ये नवीनाः छात्राः संस्कृत जिज्ञासवः उपस्थिताः सन्ति, तेषां जीवनस्य नवमार्गनिर्माणे कश्चित् दिशानिर्देशः नूनमेव अवाप्यते। एतदर्थं वक्तुं शक्नुमः यत् संस्कृत सप्ताहस्य आयोजनं संस्कृतस्य कृते वा भारतीय समाजस्य उत्थानाय विशेषोत्सवः वर्तते, जस्यायोजनम् इदानीं तु विशिष्टे संस्थाने भवति वा विशिष्टेन संस्थानेन क्रियते। कालान्तरे अयम् उत्सवः गृहे गृहे स्यात्, सामाजिक उत्सववत् अस्यायोजनं भवेत् इत्यस्माकं कल्पना वर्तते। इदानीम् अस्माकम् आभासीय पटले मुख्य वक्तृरूपेण उपस्थिताः सन्ति सर्वेषां परिचिताः मान्याः प्रोफेसर बनमाली बिस्वाल महोदयाः। एते महोदयाः इदानीं राष्ट्रीय केंद्रीय संस्कृत विश्वविद्यालये दिल्लीस्थे शैक्षिक विभागे निदेशक पदम् अलङ्कुर्वन्ति। एते पूर्वम् अत्रैव अस्मिन्नेव उत्तराखण्ड राज्ये देवप्रयागे नवनिर्मित संस्थाने आचार्य पदम् अलङ्कुर्वन्ति स्म। एतेषां विषये प्रायः सर्वे जानन्ति एव, किमधिकं वच्मि। केवलं तेषां हार्दिकम् अभिनन्दनं भवेत्। एतदर्थं प्राचार्यवर्यः प्रार्थते। अस्माकं प्राचार्यवर्यः श्री ब्रजेन्द्र कुमार सिंहदेव महोदयाः, तेषां महोदयानां वाचा अभिनन्दनं कुर्वन्तु, स्वागतं कुर्वन्तु। अथ च ये अत्र समुपस्थिताः संस्कृत जिज्ञासवः अस्माकम् अध्यापक सहचराः जे केचन अपि उपस्थिताः सन्ति, तेषां समेषां हार्दिकम् अभिनन्दनं स्वागतं व्याहरन्तु वाचा अस्माकं प्राचार्य महोदयाः। सिंहदेव जी। नमो नमः सर्वेभ्यः। ओम परमात्मने नमः। अद्य संस्कृत सप्ताह कार्यक्रमस्य तृतीयो दिवसो वर्तते। परम सौभाग्यात् अस्माकं मध्ये मुख्य वक्तृरूपेण व्याकरण शास्त्र मर्मज्ञाः, आधुनिक गद्य साहित्यकाराः, सुकवयः, सुशासकाः, नाना पुरस्कारेण पुरस्कृताः, विविध सम्मानेन सम्मानिताः, केंद्रीय संस्कृत विश्वविद्यालयस्य देवप्रयाग परिसरस्य पूर्व निदेशकाः, अधुना नवदेहलीस्थ केंद्रीय संस्कृत विश्वविद्यालयस्य शैक्षिक विभागस्य माननीय निदेशकाः, अस्माकं कृते सर्वदा मार्गप्रदर्शकाः, अग्रजाः प्रोफेसर
बनमाली विश्वाल महोदयाः विराजमाना सन्ति। अद्य महाविद्यालय पक्षतः संपूर्ण महाविद्यालयस्य परिवार पक्षतः मान्यानां विद्वद्वरेण्यानां विश्वाल महोदयानां कृते स्वागतम् अभिनन्दनं वन्दनं च करोमि। अस्माकं महाविद्यालयस्य श्रेष्ठाः वरिष्ठाः साहित्यशास्त्र पंडितप्रवराः महाकवयः विविध पुरस्कारेण सम्मानेन च विभूषिताः डॉक्टर निरंजन मिश्र महोदयस्य अस्य कार्यक्रमस्य कुशल संयोजकाः सन्ति। तेषां कृतेपि स्वागतम् अभिनन्दनं च वितरामि। अस्माकं महाविद्यालयस्य हिंदी विषयस्य सहायकाचार्यायाः डॉक्टर मंजू पटेल महोदयायाः, व्याकरण विभागाध्यक्षायाः डॉक्टर रवींद्र कुमार महोदयस्य, आंग्ल भाषायाः सहायकाचार्यायाः डॉक्टर आसीमा श्रवण महोदयायाः, डॉक्टर दीपक कोठारी महोदयस्य, डॉक्टर आलोक सेम्बाल महोदयस्य, डॉक्टर गौरव असवाल महोदयस्य, श्री मनोज कुमार महोदयस्य च अस्मिन् कार्यक्रमे स्वागतम् अभिनन्दनं च विहरामि। कार्यक्रमे समुपस्थिताः सर्वेषाम् अस्माकं छात्राणाम् अपि स्वागतम् अभिनन्दनं च अस्ति। अन्ते अहं मिश्र महोदयां निवेदयामि, कृपया ते अग्रे कार्यक्रमस्य सञ्चालनं कुर्वन्ति इति। पुनः सर्वेभ्यो नमो नमः। माइक अत्रोपस्थितानां कृते एतदेव वदामि यदद्य ये अस्माकं वक्तारः सन्ति स्वरूपेण ते परिचिताः, लेखनेनापि ते सुविदिताः। एतेषां महोदयानां लेखनी यथा पद्ये प्रसरति तथैव गद्येऽपि प्रसरति। सहैव शोध लेखने तस्मादप्यधिकतरा बलिष्ठा भूत्वा प्रसरति। यस्य विषयस्य अन्वेषणम् एतेषां महोदयानां लेखन्या भवति तद् विषयज्ञानाय एतेषां लेखपठनमेव पर्याप्तं भवति इति मन्ये। अतः सर्वे संस्कृत जिज्ञासवः ध्यानेन एतेषां श्रीमतां व्याख्यानं शृण्वन्तु, आशीर्वादं च गृह्णन्तु। यतो हि एतेषां लेखनी, एतेषां वाग्धारा भवतां कृते जीवनस्य कमपि नवीनं मार्गं नूनमेव सर्जयिष्यति इति मे विश्वासः। समयोपि नियते भवति। अतः श्रीमन्तः विश्वाल महोदयाः प्रार्थन्ते यत्ते स्वकीयाशीर्वचोभिः कृतार्थयन्तु अस्मान् विश्वाल महोदयाः। श्रूयते वा ध्वनिः? श्रूयते। वर्णानाम् अर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारौ वन्दे वाणी विनायकौ। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। इदानीं संस्कृतमातरमपि नौमि। वन्दे लोकभाषां रम्यां हृद्यां सुललितां गिरं, वन्दे विश्वमनोज्ञां तां, वन्दे संस्कृतमातरम्।
जयतु संस्कृता भाषा, जयतु भारतं महत्। संस्कृतेः परिरक्षायै वन्दे भारत भारतीम्। संस्कृतस्य जयेनैव भारतस्य जयो ध्रुवम्। अतः संस्कृतरक्षायै वन्दे भारतमातरम्। 75 वर्षेभ्यः पूर्वं प्राप्य स्वतन्त्रतां पालयत्यैषमो राष्ट्रं मुदा मृतमहोत्सवम्। गेहे गेहे तिरंगेति राष्ट्रोद्घोषो महत्तमः। तेनैव प्रेरिताश्चाद्य राष्ट्रध्वजं वयं नुमः। अमृत भारती वैभवम् इति विषयम् अधिकृत्य हरिद्वारस्थेन श्री भगवान दास आदर्श संस्कृत महाविद्यालयेन आयोजितेस्मिन् संस्कृत सप्ताह महोत्सव कार्यक्रमे तृतीय दिवसे ऑनलाइन माध्यमेन ऑफलाइन माध्यमेन च उपस्थितानां समेषां विदुषां छात्राणां च स्वागतं तथा अभिनन्दनं करोमि। महाविद्यालयस्य संरक्षकाः सर्वेषां परिसराणां महाविद्यालयानां ये संरक्षकाः भवन्ति अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य मान्याः कुलपतयः आचार्याः श्रीनिवास बरखेड़ी महोदयाः, कृपया माइक जैसे ऑन अस्ति ऑफ करो बंद। माइक कोई ना खोलें बीच में, ये याद रखें। एवमेव महाविद्यालयस्य प्रबंध समितेः अध्यक्षाः आचार्याः बिहारलाल शर्मा महोदयाः, सत्राध्यक्षाः कवयः महान्तः विद्वांसः साहित्य रसिकाः साहित्यशास्त्रज्ञाः डॉक्टर निरंजन मिश्र महोदयाः, प्राचार्याः महाविद्यालयस्य डॉक्टर ब्रजेन्द्र कुमार सिंहदेव महोदयाः, अन्ये च तत्रत्याः प्राध्यापकाः डॉक्टर रवीन्द्र कुमार आर्य महोदयाः तथा महाविद्यालयस्य अन्ये ये प्राध्यापकाः छात्राः अत्र समुपस्थिताः सन्ति। भवतां सर्वेषाम् अत्र स्वागतम् अभिनन्दनं। संस्कृत सप्ताह महोत्सवस्य शुभाभिनन्दनं। यथा मया आदौ सूचितं, स्वतन्त्रतायाः अमृत महोत्सवम् उपलक्ष्य समायोजितस्य अस्य विशिष्टसत्रस्य मुख्यो विषयः वर्तते। वस्तुतः केन्द्रीय संस्कृत विश्वविद्यालयस्य संपूर्ण केन्द्रीय संस्कृत विश्वविद्यालयस्य अयं केन्द्रीयः विषयः वर्तते अमृत भारती वैभवम् इति। सर्वे परिसराः मुख्यालयेपि अन्येषु महाविद्यालयेषु अपि एतं विषयम् अधिकृत्य विचाराः प्रवर्तन्ते। अतएव आदौ अमृत भारती वैभवं किञ्चित् विमृश्यते। अमृता भारती लोके चैकास्ति सुरभारती तस्याश्च वैभवं दिव्यं गीयते लोकमंगलम्। अमृतं निःसृतं जत्तु भाषा समुद्र मंथनात् भारते दिव्य भाषास्ति नाम्ना तत् संस्कृतामृतम्। अपशब्द रूपं विषं पीतं शब्देन ब्रह्मणा संस्कृतामृत पानेन देवायिताश्च मानवाः। देवायिताः इत्युक्ते वयमपि यदि संस्कृतामृतं सम्यक् रूपेण पास्यामः देवास्तु न भवामः, तत् देवगुणान् प्राप्तुं शक्नुमः। अतएव मया लिखितं देवायितश्च मानवाः इति। जैसे अमृत भारती इत्युक्ते संस्कृत भाषा अमृत भारती,
तस्य वैभवं संस्कृतभाषायाः वैभवम् अत्र विचारणीयम्। अत्र संस्कृतभाषा इत्युक्ते केवलं भाषा नास्ति, संस्कृतशास्त्रमपि भवति, संस्कृतसाहित्यमपि भवति, तत् समुदितं संस्कृतभाषारूपं भवति। सर्वेषु पक्षेषु अत्र विचारः न सम्भवति। तव कमपि एकं पक्षम् आश्रित्य अद्य विचारयामि, प्रसङ्गान्तरे पुनः अन्यविषये चर्चा भविष्यति। अद्य मया चिन्तितं तत्र संस्कृतसप्ताहमहोत्सवे एतद् व्याख्यानं प्रचलति, अत एव यद् भाषावैभवम् अस्ति संस्कृतभाषायाः अमृतभारत्याः, तं वैभवं या तद् वैभवम् इदानीं विमर्ष्टुम् इच्छा। संस्कृतं नाम दैवीवाक् अन्वाख्याता महर्षिभिः इति महाकवेः दण्डिनः काचिदुक्तिः प्रसिद्ध्यति। एवम् अन्यः अपि बह्व्यः उक्तयः सूक्तयः संस्कृतभाषामाश्रित्य वर्तन्ते। एतादृशीषु सूक्तिषु देवभाषा सुरभाषादि प्रयोगेण अस्याः भाषायाः श्रेष्ठत्वं सिद्ध्यति। न तु तत्र श्रेष्ठत्वं वर्तते, न तु अप्रयुक्तत्वं। देवभाषा इत्युक्ते एषा भाषा मानवीया भाषा नास्ति इति न, व्यवहारयोग्या भाषा नास्ति इति न। तत्र अप्रयुक्तत्वं या व्यवहारयोग्यत्वं तत्र नास्ति, देवभाषात्वं वर्तते। वस्तुतः एषा भाषा मानुषी वाणी अपि वर्तते, मानुषी वाग् अपि वर्तते, मर्त्यानाम् अपि इयं भाषा वर्तते एव। किन्तु एषा भाषा कदापि मृता भवितुं नार्हति, अत एव अमृता भाषा। यतोहि एषा भाषा प्राकृतिकी भाषा वर्तते, नाचुरल लैंग्वेज। यद् नाचुरल लैंग्वेज भवति, प्राकृतिकी भाषा भवति, सा मर्तुं न शक्नोति। प्राकृतिक्यः भाषाः न कदापि म्रियन्ते, किन्तु कृत्रिमा भाषा म्रियन्ते। प्रोफेसर संपूर्णानंद महोदयः सुष्ठु एव उक्तवान्, संस्कृत इज नॉट merely alive. संस्कृतं केवलं जीवितं नास्ति, but it is also medicine to make deads alive. केवलम् एतत् जीवितं नास्ति, किन्तु एतत् औषधरूपं वर्तते, यद् मृतानपि जीवयितुं शक्नोति। एषा एतादृशी जीवन्ती भाषा वर्तते, या मृतान् जीवयति, जीवयितुं शक्नोति। जीवन्त्यां भाषायां व्यवहारो भवति, साहित्यमपि लिख्यते, अतस्तत्र परिवर्तनम् अवश्यं भावि। अतः संस्कृतभाषायां किमपि परिवर्तनं न भवेत् इति यदि अस्माकम् आग्रहः भवेत्, स आग्रहः कदाचित् संस्कृतस्य हिताय न भवेत्। परिवर्तनम् आवश्यकं। याः जीवन्त्यः भाषाः सन्ति विश्वे, तासु सर्वासु जीवन्तीषु भाषासु तत्र शब्दकोशे, शब्दभाण्डागारे तत्र योजनं भवति, नवीनाः शब्दाः आयान्ति। ये वर्तमानाः ये शब्दाः सन्ति तत्र किमपि परिवर्तनमपि भवति। अत्र पाणिनीयं नास्ति इति सर्वथा यदि शब्दाः प्रचलिताः सन्ति, इदानीं लोके सर्वे जान् शब्दान् स्वीकृतवन्तः, तस्य साधुत्वे किमपि आपत्तिः, कापि आपत्तिः नास्ति, तर्हि तेषां नवीनशब्दानाम् अपि ग्रहणम् आवश्यकम् इति अहं किञ्चित् स्वविचारमपि मध्ये मध्ये उपस्थापयामि। एतत् तथ्यं मया स्वकीय संस्कृतायनकाव्ये लिखितं। मध्ये मध्ये काश्चन कारिकाः मया श्राव्यन्ते,
ताश्च कारिकाः मम संस्कृतायन काव्ये वर्तन्ते। दैवीभागविधा चेयं सुरभाषा सुसंस्कृता श्रेष्ठत्वं संस्कृतस्यास्य नामभिर्द्युत्यते शुकैः। भाषा प्राकृतिकी चेयं न मृता न मरिष्यति मृतान् संजीवयत्येषा संजीवनी पराकुचित्। भाषा नाम का भाष्यते इति भाषा भावानाम् अभिव्यक्तये प्रयुक्तानां सार्थक शब्दानां समष्टिरेव भाषा। एतत् मन्मतम्, एतत् तु स्वीकृतं तथ्यं। भाषा वैज्ञानिकानाम् ऐसा भाषा विषयिणी परिभाषा वर्तते। अनुभव ग्रहणस्य गृहीत अनुभवानां प्रकटनस्य च माध्यमः भाषा एव भवति। भाषां विना अस्माभिः गृहीतानुभवानां प्रकाशः कर्तुं न शक्यते, अनुभवग्रहणमपि कर्तुं न शक्यते। अन्येषां सविधे ये अनुभवाः सन्ति तान् अनुभवान् वयं ग्रहीतुं शक्नुमः भाषामाध्यमेन। भाषाशास्त्रस्य नियमानुसारं लोक व्यवहार प्रयोजनं विना कृपया कश्चित् माइक ऑन करोति बारं तत्र मंजू पटेल जी, कृपया आपका माइक खुला हुआ है, उसको बंद कर लीजिए। तत्र व्याघातः भवति, अतः कृपया आफ् कुर्वन्तु। इदानीं मन्ये आफ् अस्ति। अस्तु, भाषाशास्त्रस्य नियमानुसारं लोक व्यवहार प्रयोजनं विना और संप्रेषण माध्यम रूपं प्रयोजनं विना जगति कस्यापि भाषायाः उत्पत्तिः न संभवति। उत्पत्तेः आवश्यकता एव नास्ति। संस्कृतं देवभाषा अस्ति, संस्कृतं देवभाषा अस्ति। दैवशक्ति समन्वितं लोकोपयुक्त सामर्थ्यात् लोकभाषा अपि कथ्यते। तस्य च देवभाषात्वे संदेहो नास्ति कस्यचित्। सुष्ठुक्तं मुक्तकण्ठेन वेदोपनिषदादिषु, वेदेषु उपनिषत्सु सर्वत्र तस्य देवभाषात्वं प्रमाणितमस्ति। भाष्यते चेति भाषापि शास्त्राद्यर्थे प्रयुज्यते। समष्टिरपि शब्दानां भाषा भावाभिव्यक्तये अनुभवग्रहणाय भाषा भवति माध्यमः। गृहीतानुभवानां च प्रकाशमाध्यमः पुनः। यत्किञ्चित् गद्ये उच्यते मध्ये मध्ये पद्यानामपि उच्चारणं कर्तुम् उच्चये। भारतीय वाङ्मयस्य अनुशीलनेन ज्ञायते यत् संस्कृत शब्दस्य प्रयोगः संस्कृतभाषार्थे सर्वप्रथम वाल्मीकि रामायणे एव दृश्यते। भवन्तः सर्वे जानन्ति, किन्तु ज्ञातानां विषयाणामपि चर्चा अस्मिन् प्रसङ्गे संस्कृत सप्ताह महोत्सव प्रसङ्गे कर्तव्या एव। तत्र वर्तते वाचं चोदा हरिष्यामि मानुषीमिह संस्कृताम् इत्यादि उक्तिः वर्तते। यास्क पाणिनि कात्यायन पतंजलि प्रभृतीनां समये भाषार्थे संस्कृत शब्दस्य प्रयोगो नासीत्। तत्र वस्तुतः अष्टाध्याय्यां सप्तसु सूत्रेषु पाणिनिना भाषा शब्दस्य प्रयोगः कृतः। सः प्रयोगः भाषा शब्दस्य प्रयोगः संस्कृतस्य कृते एव अस्ति, न तु प्राकृतस्य कृते। संस्कृत शब्दस्य प्रयोगः पाणिनिना न कृतः। तदानीं प्रायः संस्कृतस्य कृते भाषा शब्दस्य प्रयोगो दृश्यते। पाणिनेः अष्टाध्याय्यां तत्र सूत्रेषु भाषा शब्दस्य प्रयोगः अस्त्येव। अष्टाध्यायी केवलं भाषायाः विवेचनं नैव प्रस्तौति, अपि तु संस्कृतभाषायाः विवेचनं प्रस्तौति। अष्टाध्याय्यां
यस्याः भाषायाः विवचनं भवति सा च संस्कृतभाषा एव। बहवोऽर्थाः भवन्त्येव भाषाशब्दस्य शाश्वताः, सा बोधयति वागर्थं संस्कृतं प्राकृतं वा। यद्यपि भाषाशब्दः प्राकृतमपि बोधयति, परन्तु अष्टाध्याय्यां भाषाशब्दस्य प्रयोगः संस्कृतभाषा अर्थे एव। भाषा सरस्वती प्रोक्ता संस्कृतस्य प्रसंगतः, ब्राह्मी तु भारती भाषा चामरे प्रतिपादिता। चामरे च अमरे अमरकोशे उक्तमस्ति ब्राह्मी तु भारती भाषा। यास्केन पाणिनेः पूर्वं संस्कृत वाग् उपासिता, ततः कात्यायन प्रोक्ता पतंजलि समर्थिता। एषा संस्कृत भाषा च लोक कल्याणकारिणी, लोक भाषा विधानं च तस्याः लोके महीयते। प्रमाणं लोक भाषात्वे संभाषणीय संस्कृतम्। ऐसा लोक भाषा अस्ति इति कथं वयं ज्ञास्यामः? तत् प्रमाणमपि अस्ति। इदानीं संभाषणीय संस्कृतं वर्तते, संभाषण संस्कृतं। बहवः लक्षाधिकाः अथवा ततोपि अधिकाः जनाः इदानीं संस्कृतं भाषन्ते। प्रमाणं लोकभाषात्वे संभाषणीय संस्कृतम् आद्रियते जगद्युत्वे विदेशेषु च भारते। न केवलं भारते किन्तु विदेशेषु अपि बहवः इदानीं संस्कृतं वदन्ति। इदानीं वदन्ति, पूर्वमपि वदन्ति स्म। यथा एकः प्रसङ्गः वर्तते, मण्डनमिश्रस्य समये शुकाः अपि संस्कृतं वदन्ति स्म। तत्रापि प्रमाणं वर्तते। एतेन संस्कृतभाषायाः लोकप्रियता सूच्यते। ततः प्रसङ्गः इदानीं मया प्रस्तूयते, तेन प्रसङ्गेन ज्ञायते ये संस्कृतभाषा कथं लोकप्रिया आसीत्। तदानीं शङ्कराचार्यः यदा कमपि ग्रामीणं मण्डनमिश्रस्य गृहसङ्केतं पृष्टवान्, तदा सः श्लोकेन प्रत्युत्तरितवान्। न केवलं संस्कृतेन किन्तु श्लोकमयेन संस्कृतवाक्येन तस्य उत्तरं प्रदत्तवान्। स्वतः प्रमाणं परतः प्रमाणं गिराङ्गनाः यत्र गिरं गिरन्ति, द्वारस्थनीडान्तरसन्निरुद्धं जानीहि तन्मण्डनमिश्रगृहम्। अर्थः स्पष्टः। तो सः वदति, यस्य गृहस्य समक्षं, गृहस्य द्वारे शुकः अपि, किराङ्गनाः शुकाङ्गनाः अपि संस्कृतं गिरन्ति अथवा स्वतः प्रमाणं परतः प्रमाणम् इत्यादि विषये चर्चां कुर्वन्ति। द्वारस्थनीडान्तरसन्निरुद्धं जानीहि तन्मण्डनमिश्रगृहम्। एतादृशं परिदृश्यं यत्र उपलभ्यते तज्जानीहि तदेव पंडित मण्डनमिश्रस्य गृहमिति ज्ञातुं शक्यते। भोजस्य समयेपि कश्चन तन्तुबायः संस्कृते श्लोकरचनायां निपुणः आसीदिति अस्माभिः प्रमाणानि तत्र उपलभ्यन्ते। काव्यं करोमि न हि चारुतरं करोमि, यत्नात् करोमि एवं कवयामि वयामि यामि इत्यादि प्रसिद्धमेव वचनं भवन्तः जानन्ति एव। केवलं स्मारयामि। बिल्हणस्य विक्रमाङ्कदेव चरितेपि प्रमाणम् उपलभ्यते। स्त्रियोऽपि तदानीं मातृभाषावत् संस्कृतं भाषन्ते स्म।
यत्र स्त्रीणामपि किमपि मातृभाषावद एव, यत्र स्त्रीणामपि किमपरं मातृभाषावदेव प्रत्यावासं विलसति वाचः संस्कृतं प्राकृतं च। एवं संस्कृतभाषायाः किमपि विशिष्टमेव स्वरूपं भवति, यत् स्वरूपम् अन्यासु भाषासु न लभ्यते। प्रकृतिप्रत्यय विभागेन संस्कारयुक्ता भाषा संस्कृत भाषा। संस्कृत इति संस्करोति शुद्धिं प्रापयति भावान्, या सा संस्कृत भाषा। वाक्य विश्लेषक रूपेण तत्र तत्र तत्वानां समीक्षणेन संस्कारगता या भाषा सा भाषा संस्कृत भाषा। एवं अतएव कथ्यते संस्कृते भारतस्य आत्मा प्रतिबिंबितो अस्ति। संस्कृतम् इत्युक्ते केवलं भाषा नास्ति, तत्र भारतस्य आत्मा प्रतिबिंबितो भवति। एषा भाषा भारतीय संस्कृतेः भाषा वर्तते। एषा भाषा भारतीय दर्शनस्य भाषा वर्तते, वैदिक साहित्यस्य भाषा वर्तते, एवं लौकिक साहित्यस्य भाषा वर्तते, तथा ज्ञान विज्ञानयोपि रयोपि भाषा वर्तते। अद्य यद्यपि विज्ञान विषये अहं चर्चां न करिष्ये, किन्तु संस्कृते कीदृशं समृद्धं विज्ञानं वर्तते केवलं संकेतरूपेण मम व्याख्यानस्य अन्तिमे भागे अहं चर्चिष्ये। भारते एक नैकापि तादृशी काचित् भाषा वर्तते या समग्रे राष्ट्रे सर्वैश्च भाष्यते। भवन्तः जानन्ति, यद्यपि हिंदी राष्ट्रभाषा अस्ति, तथापि हिंदी भाषां सर्वे न वदन्ति। केचन वदन्ति वयं न अवगच्छामः। एवमपि स्थितिः दक्षिण प्रान्तेषु बहवः एतादृशाः सन्ति ये हिन्दीमपि न अवगच्छन्ति, न भाषन्ते। तो सम्पूर्णे भारतवर्षे अन्यूनः 500 भाषाः उपभाषाश्च प्रयुक्ताः भवन्ति। तो सर्वजन भाषित भाषा न कापि वर्तते। एतासु 500 भाषासु न कापि एतादृशी भाषा वर्तते या भाषा सर्वैः वक्तुं शक्यते, सर्वैः अवगन्तुं शक्यते। तो सर्वजन भाषित भाषायाः अभावे परस्परं संवादे, परस्परं व्यवहारे क्लेशः अनुभूयते। न केवलं तत्र अर्थनैतिकी समस्या भवति, न केवलं राजनैतिकी समस्या भवति, किन्तु तत्र धार्मिकी समस्या, भाषा वैज्ञानिकी समस्या, अन्यः बह्व्यः समस्याः आयान्ति अस्माकं समक्षं सर्वजन भाषित भाषायाः अभावे। क्षेत्रविशेषेषु प्रयुक्ता प्रान्तीया भाषा राष्ट्रभाषा भवितुं नार्हति। यतोहि भवन्तः जानन्ति एव, प्रान्तेषु सा भाषा उच्यते। यदि वयं भारते संस्कृतम् उचितं स्थानं दास्यामः, यद् इदानीं दीयते तस्य आरम्भः जातः इति अहं वक्तुम् इच्छामि। यतोहि NEP 2020 राष्ट्रीय शिक्षानीतौ संस्कृतस्य कृते महत्त्वं प्रदत्तमस्ति। भारतीय ज्ञान प्रणाल्याम्, इंडियन नॉलेज सिस्टम, अत्र संस्कृतस्य कीदृशी भूमिका स्यात् इति वयं तु संस्कृतज्ञाः तु जानीमः,
किन्तु वयम् अपरानपि ज्ञापयामः कि भारतीय ज्ञान प्रणाली संस्कृत भाषां विना, या प्राचीन ज्ञान प्रणाली से संस्कृत भाषां विना सा ज्ञान प्रणाली अधिगन्तुं न शक्यते। अतः संस्कृत भाषां प्रति इदानीं भारतवर्षे न केवलं संस्कृतज्ञाः अपि तु सामान्याः जनाः अपि संस्कृत भाषां प्रति पश्यन्ति कि अत्र किम् अवधानं संस्कृतभाषया भवेत्। तो अस्मिन् समये वयमपि उद्योगशीलाः भवामः, प्रयत्नशीलाः भवामः, तर्हि ऐसा भाषा भविष्यत्काले कदा भविष्यति इति अहं वक्तुं नेच्छामि, तथा वक्तुमपि न शक्यते। कदाचित् राष्ट्रभाषा भवितुम् अर्हति। यदि तथा भवति, संस्कृतं भारतस्य राष्ट्रभाषा भवति, तर्हि सम्पूर्णं विश्वम् अस्माकं सम्मानं करिष्यति। भारतं यदि वयं विश्वगुरुरूपेण द्रष्टुम् इच्छामः, तर्हि तदानीमेव तत् सम्भविष्यति। संस्कृतभाषा विषये, भाषायाः महत्त्वविषये पूर्वमपि अस्माकं ये देशस्य नेतारः, राजनेतारः, देशस्य महापुरुषाः आसन्, ते उक्तवन्तः, किन्तु तस्य क्रियान्वयनं, तस्य प्रचारप्रसारः न जातः। तत् इदानीम् अहं वदामि, यतोहि केवलम् अद्य वयं न चिन्तयामः एतस्मिन् विषये। अस्माकं पूर्वजाः अपि एतद् विषये चिन्तितवन्तः। यथा भारतस्य प्रथमराष्ट्रपतिः राजेन्द्रप्रसादः उक्तवान्, ये संस्कृते न लिखन्ति स्म, तदेव आङ्ग्लभाषायां लिखितं, संस्कृतभाषायाः महत्त्वविषये लिखितम्। Our whole culture, literature and life remain incomplete so long as our scholars, our thinkers, our leaders and our educationists remain ignorant of Sanskrit. एतत् पश्यन्तु, यावत् अस्माकं तावत् अस्माकं भारतीय संस्कृति, भारतीयं साहित्यं, भारतीयं जीवनं, भारतीयं जीवनदर्शनम् अपूर्णमेव स्थास्यति, यावत् अस्माकं विद्वांसः, अस्माकं चिन्तकाः, अस्माकं नेतारः, अस्माकं शिक्षाविदः संस्कृतविषये अनभिज्ञाः तिष्ठन्ति। यावत् कालं यावत् ते अनभिज्ञाः भवन्ति संस्कृतविषये, तावत् कालं यावत् अस्माकं संस्कृतिः, भाषा, साहित्यं सर्वम् अपूर्णमेव। वस्तुतः अतएव उच्यते कि संस्कृतं केवलं भाषा नास्ति, तत्र भारतमेव निवसति। अरविन्दस्य मतानुसारं Sanskrit is the key to the heart and intimate sense of our culture, through which we can establish a vivid continuity between the still living power of our past and the uncreated power of our future. अस्माकम् अतीतस्य या शक्तिः वर्तते और भविष्यत् काले की जा अस्माकं शक्तिः असृष्टा शक्तिः, तयोः शक्त्योर्मध्ये यदि कंटिन्यूटी, यदि सेतुभूता काचित् भाषा भवितुम् अर्हति, सा भवति संस्कृतभाषा। वयम् अस्माकम् अतीतं भविष्येण सह योजयितुं शक्नुमः संस्कृतमाध्यमेन एव, अन्यः माध्यमः नास्ति। संस्कृतभाषायाः विषयां साम्प्रदायिकता नास्ति इति यथा भवन्तः जानन्ति, एषा भाषा
न कस्यापि प्रदेशस्य भाषा, न कस्यापि धर्मस्य भाषा, न कस्यापि जातेः भाषा। तर्हि एतादृशी च भाषा तद्विषये किम् अस्माभिः ज्ञायते, ज्ञात्वापि सर्वं क्रियान्वयने वयम् असमर्थाः। किन्तु वयं यदि सामान्यान् अपि जनान् एतद्विषये जागरूकान् करिष्यामः तर्हि किञ्चित् कश्चित् सुपरिणामः एव आगमिष्यति। संस्कृतभाषा क्लिष्टभाषा एवं मन्यन्ते स्म, इदानीमपि बहवः मन्यन्ते अरे संस्कृतं अतीव क्लिष्टा भाषा अस्ति। तद्विषये अपि किञ्चित् वक्तुम् इच्छामि। ताः सर्वाः भाषाः क्लिष्टा भवन्ति यासाम् अवबोधने क्लेशः भवति। वस्तु अद्यत्वे यथा वयम् अनुभवामः, अद्य सर्वत्र संस्कृतसप्ताहमहोत्सवः प्रचलति, अस्माकं मुख्यालये अपि। अत्र शास्त्रविषये चर्चा, काव्यविषये चर्चा सर्वं भवति। ये संस्कृतेतरा विद्वांसः आचार्याः अत्र आयान्ति, तान् यदि पृच्छामः किं संस्कृते भवान् संस्कृतम् अवगन्तुं शक्नुवन्ति, ते वदन्ति भवन्तः वदन्तु, वयम् अवगच्छामः, वक्तुं न शक्नुमः किन्तु अवगच्छामः। तर्हि यस्याः भाषायाः अवबोधने क्लेशो नास्ति, सा भाषा क्लिष्टा कथं भवितुमर्हति। तत्र शास्त्रे शास्त्रीया भाषा वर्तते अथवा काव्ये आलङ्कारिकी भाषा वर्तते, सा कदाचित् सर्वेषां कृते येषाम् अध्ययनं नास्ति तेषां कृते क्लेशकरी भवेत्। किन्तु सामान्यभाषा, सम्भाषणभाषा, तस्य न कुत्रापि केनचित् वा क्लेशः अनुभूयते। विशिष्य भारतीयानां कृते संस्कृतं क्लिष्टं भवितुमेव नार्हति। भारतीयभाषासु प्रायः संस्कृतस्य तत्समशब्दाः तद्भवशब्दाश्च प्रयुज्यन्ते। न केवलम् आर्यभाषासु अपि तु द्रविडभाषास्वपि संस्कृतशब्दाधिक्यं दृश्यते। एकं तथ्यं केवलमहं सूचयितुम् इच्छामि, भवन्तः वा कदाचित् जानीयुः। सप्तभागेषु एकः तामिल् बृहत्कोशः निर्मितः वर्तते, प्रकाशितोऽपि वर्तते। तत्र 40,000 संस्कृतशब्दाः एव वर्तन्ते। यदि तान् शब्दान् पश्यामः, तत्समशब्दाः 40,000 बी राघवन महाशयः वदति, इट इज पॉसिबल टू स्पीक sentences made of holy Sanskrit and be understood in Tamil. केवलं संस्कृत शब्दानेव आश्रित्य तमिल वक्तुं शक्नुमः। तमिल शब्दान् न व्यवहारः, केवलं संस्कृत शब्दान् चित्वा तमिल भाषा वक्तुं शक्यते। शब्दाः तत्र भविष्यन्ति, प्रत्ययः तु तमिल भाषाया स्युः, and it can be understood by Tamil. ये बोला भी जा सकता है और समझा भी जा सकता है। ये बी राघवन महोदय का वचन है। तो इसलिए अतएव संस्कृतम आधुनिकं वर्तते, प्राचीनमपि वर्तते। प्राचीनत्वम् आधुनिकत्वम् उभयोऽत्र समाहारः समन्वयः द्रष्टुं शक्यते। चिरपुरातनी अपि इयं भाषा नित्य नूतना वर्तते। अतएव ऋग्वेदस्य उषःसूक्त प्रसंगे यथा लिखितमस्ति, मन्त्रमस्ति, अस्याः भाषायाः प्रसंगे अपि तत् तथ्यं सुसंगतं दृश्यते। पुराणी देवी जुवती पुरंध्री इति। अस्य पुरातन स्वरूप विषये अधिकं न वक्तव्यं, यतोहि वयं सर्वे संस्कृतज्ञाः, संस्कृतं पठामः, संस्कृतशास्त्राणि
पठितवन्तः पठामः अपि, परन्तु एतस्य नित्यनूतनत्वप्रसङ्गे किञ्चिदेव उक्त्वा अहं विरमामि। संस्कृतभाषायाः यत् सामग्रिकं स्वरूपं यदि अनुशीलयामः तर्हि पश्यामः यद् वैदिककालात् प्रयुक्तायाम् अस्यां भाषायां तत्र वैदिकमपि संस्कृतमपि लौकिकमपि संस्कृतं भवति। तत्र वैदिकसंस्कृते काचित् भिन्नता वर्तते, तथापि अस्यां भाषायाम् इदानीं प्रभूतम् अभिनवसाहित्यं विरच्यन्ते। यथा अस्माकं कवयः तत्र डॉक्टर निरञ्जन मिश्र महोदयः सन्ति, ते गद्ये काव्यानि लिखन्ति, उपन्यासान् लिखन्ति, अपरं च महाकाव्यानि लिखन्ति, सर्वं लिखन्ति। अभिनवसाहित्यं नित्यं रच्यते, तैः रच्यन्ते, साहित्यं रच्यते, अन्यैः अपि बहुभिः कविभिः रच्यते। एवं संस्कृतभाषायाः वाङ्मयस्य यदि प्राचीनकालात् अद्यतनं कालं यावत् पश्यामः तत्र विभागाः कल्पयितुं शक्यन्ते। यथा प्राग्वैदिककालः संस्कृतस्य, वैदिककालः, वेदोत्तरकालः, पौराणिककालः, शास्त्रीयकालः, एवमेव काव्यकालः, आधुनिककालः, एवं वक्तुमर्हति। विभिन्नाः कालखण्डाः आगता, तेषु कालखण्डेषु संस्कृतस्य परिवर्तने स्वरूपे किमपि परिवर्तनम् आगतं, किन्तु संस्कृतं संस्कृतमेव। एवमेव पत्रपत्रिकाः अभिनवाः प्रकाश्यन्ते। प्राचीनाः अपि पत्रिका 1866 वर्षात् आरभ्य अद्यावधि नैकाः शताधिकाः पत्रिकाः प्रकाश्यन्ते। काशी विद्या सुधानिधि पण्डितपत्रिका इति नाम्ना प्रसिद्ध्यति। संस्कृतस्य प्रथमा नियमिता पत्रिका विद्यते। वस्तुतः अस्याः पत्रिकायाः प्रथम अङ्कस्य यः प्रकाशनकालः स एव प्रकाशनकालः संस्कृत जर्नलिज्म, संस्कृत पत्रकारिकायाः उदयकालः। अस्मिन् वर्षे मुखपुस्तके भवद्भिः दृष्टं स्यात्। तत्र पत्रकारितायाः उदयकालः अस्माभिः दृष्टः, प्रचारितः। अपरं यत् पक्षम्, अपरः यः पक्षः तत् सङ्गणकं संस्कृतम्, अतः संस्कृते विज्ञानं, संस्कृतं विज्ञानं च, संस्कृतं सङ्गणकं च इत्यादि विषयाः भवन्ति अद्यतन शोधस्य, तत्र भाषणस्य, लेखस्य। तो सङ्गणकं संस्कृतं च अयं प्रसङ्गः अतीव महत्त्वपूर्णः। यद्यपि वयं किञ्चिदेव जानीमः, अहमपि पूर्णरूपेण न जानामि कियत् तत्र कियान् विकासः तत्र जातः। अद्यतनात् कालात् 2006 वर्षेभ्यः पूर्वं पाणिनेः यः समयः वर्तते तद्विषये वक्तुमिच्छामि। पाणिनिना एवं कश्चित् चमत्कारः कृतः यद् अद्य सः सूपर् कम्प्यूटर् इति उच्यते। महर्षेः पाणिनेः समयः यद्यपि सर्वजनस्वीकृतः समयः नास्ति, तथापि ईसापूर्व 4th शताब्दात् 6th शताब्दयोर्मध्ये, ईसापूर्व 4th 6th शताब्दयोर्मध्ये तस्य कालः स्वीक्रियते। तेषां विषये, पाणिनेः विषये वयं भवन्तः सर्वे जानन्ति। तत्र पाणिनिना अष्टाध्याय्यां प्रायः 400 सूत्रेषु, यदि संख्यां वदामः तर्हि 3965 सूत्रमाध्यमेन
संस्कृतभाषा ही एतादृशी वैज्ञानिकता प्रदत्ता यद् विद्वद्भिः अद्य अष्टाध्यायी संगणक विज्ञान संरचनया बहुसाम्यं स्थापयति इति प्रतिपाद्यते। तत्र अष्टाध्यायीं दृष्ट्वा एव इदानीं वैज्ञानिकाः वदन्ति यत् एषा अष्टाध्यायी भाषा एवं वर्तते, सा भाषा कंप्यूटर संगणक भाषया सह तत्र साम्यं वर्तते। कंप्यूटर माइंड आसीत् पाणिनि, अद्य पाणिनेः इदं व्याकरणं कंप्यूटर प्रोग्रामिंग इत्यस्य कृते नेचुरल लैंग्वेज, यथा अहं वदति प्राकृतिकी भाषा भवितुम् अर्हति इति एते शोधकर्तारः जे एतद्विषये जे चिन्तयन्ति ते प्रमाणीकृतवन्तः। तेषां मते अष्टाध्याय्याः एतानि सूत्राणि क्वचित् यथावत् अथवा क्वचित् पुनर्गठितानि कृत्वा सूत्राणि किञ्चित् पुनर्गठनानि कृत्वा एतत् लक्ष्यं प्राप्तुं शक्यते। अत्र विद्वांसः कार्यं कुर्वन्त्यपि, अहं विशेषज्ञो नास्मि, केवलं किञ्चिदेव तद्विषये यत् या सूचनां मत्पार्श्वे वर्तते तद्विषये एव किञ्चित् उक्त्वा विरंसे। पाणिनीयव्याकरणस्य वैज्ञानिकतारूपतथ्येन वयं परिचिताः। तत्र अस्माकं पाणिनीयव्याकरणे वैज्ञानिकता वर्तते, अस्मिन् विषये अस्माकं सन्देहः नास्ति, वयं जानीमः। किन्तु संस्कृतस्य संगणकशकस्य कृते एषा नेचुरल लैंग्वेज भवितुमर्हति तद्विषये केचन जानन्ति, वयं सर्वे न जानामः। भवितुम् अर्हति इति जानीमः, कथं भवितुम् अर्हति इति ये शोधं कुर्वन्ति ते एव इदानीं वक्तुं शक्नुवन्ति। तो संगणकस्य कृते उपयुक्ता भाषा इयं वर्तते। अस्य तथ्यस्य पृष्ठभूमौ पाणिनीयव्याकरणमिति तत्र वदन्ति। तत्र 1985 तमात् वर्षात् 7 मई 1985 इत्यस्मिन् दिनाङ्के भारतस्य सर्वेषु प्रसिद्धवार्तापत्रेषु काचित् वार्ता आगता यत् भारतीय विद्याभवने मुम्बय्यां प्राच्यविद्याविदः प्रोफेसर काणे महोदयस्य स्मृतौ एका व्याख्यानमाला आयोजिता आसीत्। तत्र हिन्दूधर्मशास्त्रं नाम्नी सा व्याख्यानमाला आसीत्। तस्यां व्याख्यानमालायां नानी पाल्किवाला महोदयः एतत् तथ्यं सर्वप्रथमं अस्मत् समक्षम् आनीतवान्। तत्र नासा कालिफोर्नियातः प्रोफेसर रिक ब्रिक्स महोदयस्य एकः लेखः नॉलेज रिप्रेजेंटेशन इन संस्कृत एंड आर्टिफिशियल इंटेलिजेंस शीर्षकेण प्रकाशितः। दि आर्टिफिशियल इंटेलिजेंस इत्यस्यां पत्रिकायां तद् आधारेण एव तत्र नानी पाल्किवाल महोदयेन तत् प्रकाशितम्। अस्तु, तद्विषये बहु गम्भीरतायां न गच्छामः। तो व्याकरणस्य या शाब्दबोधप्रक्रिया वर्तते सा शाब्दबोधप्रक्रिया संगणकस्य कृते नेचुरल लैंग्वेज अस्ति। अत एव अद्यत्वे बहुत्र भारतवर्षे नेचुरल लैंग्वेज प्रोसेस NLP इति पाठ्यक्रमः आरभ्यते, क्वचित् चलत्यपि। अस्माकं केन्द्रीय संस्कृत विश्वविद्यालये अपि ये आधुनिकविषयाः आधुनिकपाठ्यक्रमाः सञ्चालयिष्यन्ते, तेषु एकः पाठ्यक्रमः नेचुरल लैंग्वेज प्रोसेस अपि भविष्यति।
अस्तु, एवं बहु वक्तुं शक्यते। तत्र संस्कृतं विज्ञानम् इति एकः अपरः पक्षः वर्तते। अद्य मया संस्कृतस्य भाषा वैभवम् इति पक्षम् आश्रित्य किञ्चित् भाषितं। तद्विषये भवन्तः जानन्ति। केवलं मया तेषां तथ्यानां किञ्चित् स्मरणं कारितं। भवन्तः सर्वे मां समयं दत्तवन्तः, अतः आयोजकेभ्यः सर्वेभ्यः हार्दान् कृतज्ञतां विज्ञाप्य विरमामि। धन्यवादः। सादरं नमो नमः। कोटिशः धन्यवादाः भवन्तः। वस्तुतः संस्कृतभाषा वैभवमादाय इदानीं भवद्भिः प्रायः एकहोरात्मके काले एव जे विषयाः समुपस्थापिताः तेषां विषयाणां पृथक् पृथक्तया अध्ययनाय छात्राणां कृते वा जिज्ञासूनां कृते वर्षाणि यास्यन्ति इति तु सत्यं। मूलतः यद् भवता प्रतिपादितं तत् समेषां कृते पाथेयमिव अस्ति। यतोहि संस्कृतभाषा एका तादृशी भाषा वर्तते यत्र इदानीं हिंदीं ये वदन्ति कि समतायाः अधिकारः, समतायाः अधिकारस्तु अनयैव भाषया भवितुमर्हति। यतोहि अत्र न क्षेत्र विवादः, न जाति विवादः, न जन विवादः, न पौर्वापर्य विवादः। पुराकाले महाकाव्यं लिख्यन्ते स्म, इदानीं गीतानि लिख्यन्ते, क्वचिदपि विवादो नास्ति। राजेन्द्र मिश्र महोदयाः कजरी लिखन्ति, क्वचित् विवादो नास्ति। गजल कविता सोरठा छंद सवैया इत्यादि सर्वासु विधासु रचनाः भवन्ति, तत्र क्वचिदपि विवादो नास्ति। अत्रापि इदानीमपि पूर्वकालिक महाकाव्यानि, खंडकाव्यानि, गद्यकाव्यानि विरच्यन्ते। अर्थात् भवता यत् प्रतिपादितं यत् प्राचीना स्थिति, वर्तमान काले की स्थिति, भविष्यत काले की स्थिति, तीसरीषु अपि स्थितिषु यदि समेकित सिद्धान्तः वर्तते तो सः सिद्धान्तः अस्यामेव भाषायां वर्तते इति सत्यम्। संस्कृत भाषा सदृशी सरला भाषा प्रायः काचिदन्या नास्ति इति जानन्ति सर्वे, परन्तु केचन तादृशाः जडाः सन्ति जे ज्ञात्वापि अटकं कुर्वन्ति। तदहृदये भयमस्ति वस्तुतः यदि ते संस्कृतस्य प्रोत्साहनं करिष्यन्ति तर्हि भारतीय युवकाः संस्कृतं प्रति अग्रेसराः भविष्यन्ति। यदि ते युवकाः संस्कृतं प्रति अग्रेसराः अभविष्यन् तर्हि नूनमेव तेषां तानि आपणानि प्रचलन्ति मिथ्याचारस्य, वितण्डावादस्य, तानि आपणानि पिहितानि भविष्यन्ति। अतएव ते बलात् आधारं विना केवलं वितण्डावादेन प्रचारयन्ति यत् एषा मृता भाषा इत्यादि की न जाने किं किम्। जानन्तु भवन्तः ज्योतिषीणां हस्ते पाम टॉप भवति। कथं? तो 12 गृहस्य चक्रं भवति। केवलं 12 गृहस्य चक्रदर्शनेनैव कस्यापि जीवनस्य सर्वेषां मार्गाणां, सर्वेषां विषयाणां, सर्वासां समस्यानां, सर्वेषाम् उपायानां विवेचनं कुर्वन्ति ते। तर्हि किम् एतत् कंप्यूटर् नास्ति? पाणिनि व्याकरणं तु सर्वे जानन्ति एव। 14 सूत्रे संपूर्ण भाषा तेन सन्निहिता वर्तते। अतः संस्कृतेन सर्वं भवितुमर्हति,
सर्वम् अस्ति, परन्तु आवश्यकता वर्तते अस्माकं प्रयासस्य। एतेषां महोदयानां मुखात् भवद्भिः श्रुतं यत् वैदिककालादारभ्य इदानीं पत्रपत्रिका माध्यमेन कथं संस्कृतस्य प्रचारः प्रसारो विधीयते, संस्कृतस्य महत्त्वं कीदृशं, जीवने तस्य उपयोगिता कीदृशी इति सर्वं भवद्भिः श्रुतम्। अतः भवतां पक्षतः एतेषां महोदयानां कोटि कोटि धन्यवादः। तो सामान्यतः सभायाः नियमपालनाय अहं वदामि केवलं मंजू पटेल जी जहाँ कहीं वो उपस्थित है तो वो कृपया धन्यवाद ज्ञापन करें। जी गुरुजी। हाँ, विश्वाल महोदय जो कि पहले देवप्रयाग विश्वविद्यालय में कुलपति भी रह चुके हैं और अभी संस्थान में एकेडमिक विभाग में डायरेक्टर भी हैं। आपका व्याख्यान हम सभी के लिए लाभान्वित हुआ और प्राचार्य महोदय के सहयोग और मिश्र गुरुजी के संयोजन से जो ये कार्यक्रम शुरू किया गया है सप्ताह भर का, जिसमें हमारा स्वतंत्रता दिवस और रक्षाबंधन दोनों ही सम्मिलित हुए हैं, तो उन त्योहारों की शुभकामनाएं देते हुए और सभी साथी और मेरे बच्चे सब लोग लाभान्वित हुए होंगे ऐसा मैं समझती हूँ आपके व्याख्यान से। और आपने एक बहुत महत्वपूर्ण बात कही कि परिवर्तन संभावित है और उसको हम सभी को अपनाना चाहिए, और बहुत सारी बातें कही, लेकिन इस बात को मैं विशेष रूप से उल्लेखित करना चाहूँगी और पुनश्च कहना चाहूँगी कि हमारे साथी और बच्चे निश्चित रूप से इस व्याख्यान से लाभान्वित हुए होंगे और आगे भी आपका मार्गदर्शन हमें हमेशा प्राप्त होता रहेगा। इसी के साथ आप सभी का धन्यवाद। धन्यवादः। इदानीं शान्तिश्लोकेन अद्यतनीय गोष्ठ्याः समापनं भविष्यति। हरि सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। पुनर्मिलामः। स्वः। पुनर्मिलामः। नमो नमः। धन्यवाद। नमो नमः। नमो नमः।